डॉक्टर रमेश कुमार पांडे महोदय, परम माननीय श्री चांदकिरण सलूजा महोदय, सभायाम् उपस्थिताः शास्त्रज्ञाः, वेदज्ञाः, दैवज्ञाः, विद्वांसः, ये जीवने महत् तपः आचरितवन्तः तादृशाः तपोधनाः, ज्येष्ठकार्यकर्तारः, मातरः, भगिन्यः, भ्रातरः, यत् क्षेत्रम् उडुपी क्षेत्रं यत्र कनकदासः इति यः उपेक्षिततम जातौ जातः, परंतु महान् भगवद्भक्तः श्रीकृष्ण दर्शनाय अत्र मंदिरं प्रविवीक्षुः मंदिरद्वारम् आगतः, परंतु प्रवेशात् निवारितः, अलब्धप्रवेशः, सः खिन्नः, भगवतः दर्शनकांक्षु मंदिरस्य पृष्ठभागे भित्तेः अपरपार्श्वे स्थित्वा भगवतः श्रीकृष्णस्य भक्तिगानं कृतवान्। तस्य गीतं श्रावं श्रावं भक्तिं दर्शं दर्शन भगवान् श्रीकृष्णः विग्रहरूपी श्रीकृष्णः एव अर्धवृत्त परिभ्रमणं कृत्वा पृष्ठतः कनकदासस्य दिशि दृष्टवान्। भित्तौ अपि रन्ध्राणि जातानि। तस्य कनकदासस्य दर्शनक्षेत्रं कृष्णदर्शनक्षेत्रमिदम् उडुपी सामाजिकसमरसतायाः स्फूर्तिकेन्द्रम्। अस्मिन्नेव स्फूर्तिकेन्द्रे विश्वहिन्दूपरिषदः प्रथम धर्मसम्मेलनं यदा जातं तदा हिन्दवः सोदराः सर्वे न हिन्दुः पतितो भवेत् इति उद्घोषः मठाधिपैः, स्वामिभिः, जगद्गुरुभिः हिन्दू समाजाय कृतः। यस्य उद्घोषेण बहुभ्यः वर्षेभ्यः हिन्दू समाजे यत् कलङ्कभूता अस्पृश्यता आसीत् तस्य निवारणाय प्रथम उपक्रमः जातः। तस्मिन् उडुपी क्षेत्रे संस्कृतभारत्याः अधिवेशनं भवति। तदपि कार्यारम्भस्य 35 वर्षाणाम् अनन्तरं तस्य किञ्चन महत्त्वमस्ति अद्यतनकालघट्टे। पुनरपि अस्य क्षेत्रस्य वैशिष्ट्यमिदं यत् अत्र ये इदानीं पर्यायपीठाधीशाः सन्ति, पूज्य पेजावर मठाधीशाः, पूज्य जगद्गुरवः विश्वेशतीर्थस्वामिनः, येषां कुलपतित्वे हिन्दुसेवा प्रतिष्ठानं यद् तस्य संस्कृतविभागरूपेण कार्यारम्भः यदा जातः तदा 82तमे वर्षे शिवमोग्गसमीपे मत्तूरु इत्यत्र ग्रामे संस्कृतसम्भाषणशिबिराणि अभवन्। तस्य शिबिराणां समापन कार्यक्रमे ग्रामस्य वैदिकाः अपि आसन्, सामान्यजनाः अपि आसन्, कृषकाः अपि आसन्, तथा कथित अस्पृश्य उपेक्षित बान्धवाः अपि आसन्। तत्समाजबन्धुः अपि तत्र स्वीयम् अनुभवं संस्कृतेन उक्तवान्। तस्मिन्नेव कार्यक्रमे तस्यैव जनपदस्य सागरप्रान्तस्य सूडुमने ग्रामस्य कश्चन सूर्यनारायणभट्ट नामकः स्वस्य संस्कृताध्ययनानन्तरं कृषिकरणाय ग्रामं गतः। अनधीतसंस्कृतां पत्नीमपि संस्कृतं पाठयित्वा पश्चात् पुत्री पुत्रयोः अपि संस्कृतशिक्षणमात्रं न, भाषाशिक्षणमात्रं न, सिद्धान्तकौमुदी पाठनमपि कृतवान्। यस्य गृहे संस्कृतव्यवहारः भवति स्म
तस्य सूर्यमण्ड रामचन्द्रभट्टस्य सम्माननकार्यक्रमः अपि तस्मिन्नेव मत्तूरु ग्रामे सम्भाषणशिबिर समारोपकार्यक्रमे संस्कृतगृहस्वामिनः तस्य सम्माननमपि आसीत्। यस्मिन् कार्यक्रमे पूज्य पेजावरमठाधीशाः विश्वेशतीर्थस्वामिनः आगताः आशीर्वादभाषणं कुर्वन्तः ते अवदन् अयं मत्तूरु ग्रामः अत्र संस्कृतं सर्वे संस्कृतेन वदन्ति, समाजस्य सर्वबान्धवाः अत्र संस्कृतेन वदन्ति, अयं ग्रामः संस्कृतग्रामः इति तैः उद्घोषितः। तेषां पूज्यानां स्वामिपादानां यदेकवाक्यम् अयं ग्रामः संस्कृतग्रामः भवतु इति सा कल्पना अद्य देशे कति लक्षजनानां कृते प्रेरणां ददात्, कल्पनां ददात्। संस्कृतग्रामः पुनरपि ग्रामे ग्रामे संस्कृतं भवितुमर्हति इति आत्मविश्वासः जागृतः। अद्य बहवः ग्रामाः एवं संस्कृतग्रामनिर्माणप्रयत्नपथि सन्ति। ते एव पेजावरश्रीचरणाः अस्मभ्यम् आरम्भे एव हिन्दुसेवा प्रतिष्ठानस्य कुलपतिरूपेण एकां कल्पनाम् अददन्। का कल्पना? सर्वः अपि हिन्दुः स्वस्य सम्पादने अथवा सङ्ग्रहे 99% स्वनिमित्तं स्वकुटुम्बाय व्ययीकरोतु, 1% समाजाय ददातु। सम्पादने सङ्ग्रहे वा 1% समाजाय दद्यात्। तेषां श्रीचरणानां संकल्पनां स्वीकृत्य हिन्दुसेवा प्रतिष्ठानेन तदा संस्कृतविभागेन आरम्भतः अपि वयं कार्यकर्तृभ्यः सर्वेभ्यः निवेदयामः यत् भवतः सम्पादने 1% संस्कृतकार्याय ददातु। तेन रूपेण सङ्गृहीतनिधिः एव समाजनिधिः। सः समाजनिधिः एव संस्कृतभारत्याः अपि अद्य कार्यस्य धनराशेः आधारः। तां संकल्पनामपि दत्तवन्तः पूज्य पेजावरश्रीचरणाः आरम्भकालतः। अद्य एतस्मिन् 35 वर्षाणां कार्यानन्तरम् आरम्भतः अपि कार्यं कुर्वाणाः बहवः कार्यकर्तारः अत्र उपस्थिताः। ते अपि सर्वे अपि स्मरन्ति अस्माकं पूर्णकालिककार्यकर्तृषु आद्यः कार्यकर्ता श्रीमान् जनार्दन हेगडे महोदयः इदमिदानीमत्र उपस्थितः आसीत्, परन्तु स्वास्थ्यकारणेन अन्यत्र गतवान्। अतः तस्य नाम वक्तुं मम इदानीं धैर्यमागतम्, अत्र नास्ति इति कारणेन। यस्तावत् आरम्भतः अस्मान् सर्वान् पूर्णकालिककार्यकर्तॄन् भाषाशुद्धता निमित्तं, अर्थशुचिता निमित्तं, कार्ये जीवने अनुशासन निमित्तं पदे पदे अस्मान् परिष्करोति स्म। तस्य अग्रजस्य कारणेन वयं सर्वे अद्यापि कार्यकर्तारः स्मः। अद्य अयं मान्य ना कृष्णप्प महोदयः अपि स्मर्तव्यः, यथा तदा 81तमे वर्षे कर्णाटकस्य संस्कृत राष्ट्रीय स्वयंसेवक संघस्य प्रान्तप्रचारकः आसीत्। केचन कार्यकर्तारः युवानः कार्यकर्तारः भवितुं बेङ्गळूरु आगतवन्तः। तान् उपवेश्य किं करिष्यन्ति पृष्टवान्। पत्रिकां करिष्यामः, संस्कृतपत्रिकां करिष्यामः। पठितारः के? उत्तरं नासीत्। पठितॄणां निर्माणं करोतु प्रथमं। समीचीनं, कथं करणीयं? भवन्तः यथा इदानीं सम्भाषणं कुर्वन्ति तथा सरलसंस्कृतसम्भाषणपाठनं करणीयं। किं शक्यते? शक्यते? पन्थाः स्पर्धा आह्वानं स्वीकुर्मः, चालेञ्ज् स्वीकुर्मः। कति दिनेषु पाठयितुं शक्यते? भवन्तः वदन्तु कति दिनेषु पाठनीयं? 10 दिनेषु पाठनीयं। पाठयामः। एवम् आरब्ध संस्कृत संभाषण शिबिरं तस्य ना कृष्णप्प महोदयस्य कल्पना शिशुः संभाषण शिबिरम्। अद्य संभाषण शिबिर माध्यमेन देशे 1 कोट्यधिक जनानां संभाषण परिचयः जातः। लक्षाधिक शिक्षकाणां
भाषाशिक्षण प्रशिक्षणं जातम्। तथा संस्कृत संभाषण आंदोलन रूपेण आरब्धमिदं कार्यं 94तमे वर्षे यदा क्रमशः बेंगलूरे आरब्धमिदं कार्यं देशव्यापी जातं तदा चिन्तनम् अभवत् यत् बहवः देशे संस्कृतार्थं कार्यं कुर्वन्ति, श्रद्धया कार्यं कुर्वन्ति, निष्ठया कार्यं कुर्वन्ति, बह्व्यः संस्थाः सन्ति, बह्व्यः संस्कृतपरिषदः सन्ति, एवं व्यक्तयः परिषदः संस्थाः च संघाः च बहवः संस्कृतार्थं कार्यं कुर्वन्ति। एतेषां सर्वेषां संयोजनं कृत्वा एकसूत्रतया एकस्वरेण ऐकमत्येन सम्मिलित कार्ययोजनया यदि कार्यं करणीयं तर्हि केन्द्रभूता काचित् संस्था भवेत्, संघटनं भवेत् इति विचारं कृत्वा सर्वेषां सहमतिं प्राप्य संस्कृत भारती इति नाम्ना संघटनस्य आरंभकर्तृषु अन्यतमः अपि च संस्थापक अध्यक्षः मान्य कृ सूरनारायणराव महोदयः, सः अपि अद्य अत्र स्मर्तव्यः। यस्य सूरनारायणराव महोदयस्य निरन्तर मार्गदर्शनेन सर्वे अपि वयं कार्यकर्तारः कार्यमपि शिक्षितवन्तः, जीवनम् अपि शिक्षितवन्तः। ते सूरनारायणराव महोदयः उदारहृदयाः, अस्मान् सर्वान् पदे पदे कथं कार्यं करणीयम् इति अग्रे अग्रे अस्मान् बोधयन्तः नयन्ति स्म अग्रे। एवं एतादृशैः ज्येष्ठैः बहुभिः अहं तु कतिचन उदाहरणरूपेण कतिचन नामानि अत्र अहम् उक्तवान्। तथा तु वीरगाथायां समर्पण कथायां बहूनां नामानि वक्तुं शक्यन्ते, नायम् अवसरः तदर्थम्। तेषां सर्वेषां मार्गदर्शनस्य कारणेन अद्य संस्कृतभारती भारते विश्वे अन्यान्य देशेषु च कार्यं करोति। अत्र गल्फ न केवलं भारते, गल्फ देशेषु पूर्णकालिककार्यकर्तारः सन्ति, अमेरिका देशे पूर्णकालिककार्यकर्तारः सन्ति, 38 देशेषु भारते प्रशिक्षणं प्राप्य गत्वा तत्र संस्कृतार्थं यत्किञ्चित् कार्यं कुर्वाणाः कार्यकर्तारः सन्ति। इदानीं यः कालघट्टः अस्ति सः अपि अत्यन्तं विशिष्टः कालघट्टः। कार्यस्य 35 वर्षाणि अभवन्निति कारणेन विशिष्टकालं घट्टः इति मया न कथ्यते, परन्तु भगवतः संकल्पः कृतमस्ति, अहं न जानामि। यतः संस्कृतभारत्यां वयं बहुभ्यः वर्षेभ्यः किञ्चित् कञ्चन विषयं वदन्तः स्मः। संस्कृतक्षेत्रे इदानीं प्रशंसा परम्परा अस्ति। आत्मप्रशंसा,
अथवा अन्यस्य मुखप्रशंसा। मंचे विद्यमान सर्वे परस्परम् अहो रूपम् अहो ध्वनिः इति परस्परं प्रशंसां कुर्वन्ति। सा प्रशंसा परंपरा परिवर्तनीया इति वयं सर्वदा वदामः। अत्र आगमनात् पूर्वमहं किञ्चित् आनन्देनैव आगतवान्। पूज्याः श्रीचरणाः अत्र न सन्ति, अतः तेषां विषये अहं किञ्चित् वक्तुं शक्नोमि। अतः कथं श्रीचरणानां मार्गदर्शनेन कार्यारम्भः जातः इति वक्तुं मया अवसरः प्राप्तः। नो चेत् अहमपि मुखप्रशंसां कृतवान् अभविष्यामि। ततः अहं रक्षितः। परन्तु एतावत् अहं निवेदयामि यत् भवताम् आशीर्वादेन एव, भवतां तपसः वचनैः एव यदुक्तं तत् स्वीकृत्य वयम् अद्यापि कार्यं कुर्वन्तः स्मः। एवम् इदानीं यः विशिष्टकालघट्टः अस्ति, उभयमपि एककाले वयं पश्यन्तः स्मः। एकत्र अत्र भिन्नभिन्नवार्ताः शृणुमः, याः वार्ताः श्रुत्वा अस्माकं मनः अत्यन्तम् उद्विग्नं भवति। मध्यप्रदेशे नवम-दशमकक्षयोः तृतीयभाषास्थाने तत्र व्यावसायिकशिक्षा कौशलानां शिक्षणं पर्यायरूपेण स्थापितवन्तः इति वार्ता आगच्छति। अन्यस्मिन् दिने इदमिदानीम् उत्कलप्रान्तकार्यकर्तारः आगत्य मां पत्रं दर्शयन्ति। ओडिस्साप्रान्ते तत्र तृतीयभाषास्थाने स्किल्स् शिक्षणस्य इदानीम् आयोजनं कृतवन्तः। तेन संस्कृतस्य हानिः जायते इति। 15 वर्षपूर्वं यदि 128 विश्वविद्यालयेषु संस्कृत PG विभागाः आसन्, इदानीं UGC चेर्मन् वदति केवलं 110 विश्वविद्यालयेषु PG विभागाः सन्ति। इति एवं प्रकारेण भिन्न हृदय विद्रावक मनश्चिन्ताजनक वार्ताः श्रूयन्ते। एकः पक्षः। इद एकं चित्रम्, अहं तस्य अधिकम् उल्लेखं न करोमि, यतः मम अपेक्षया अधिकं भवन्तः एव जानन्ति। एतदर्थं वयम् अधिकं तत् न वदामः यत् अस्माकं ज्येष्ठाः अस्मान् रोदनं न शिक्षितवन्तः, अभावभाषणं न शिक्षितवन्तः, अविद्यमानं वक्तुम् अस्मान् न बोधितवन्तः, भावं वक्तुं बोधितवन्तः, किं करणीयं तत् चिन्तयितुम् अस्मान् शिक्षितवन्तः। तर्हि अपरं दृश्यम् एतदस्ति यत् संस्कृतार्थं कति जनाः अद्य किमपि कर्तुं सज्जाः। अत्रैव पश्यतु, भवन्तः एव अनुभवन्ति। ह्यः आरभ्य याः व्यवस्थाः कुर्वन्तः सन्ति कार्यकर्तारः, प्रबन्धकाः, सर्वे संस्कृतानुरागिणः, सर्वविधव्यवस्थां कर्तुं सज्जाः। समाजे संस्कृतानुरागः महाशक्तिरूपेण अस्ति। बाह्यः संस्थाः वदन्ति अहं कर्तुं सज्जः, अहं संस्कृताय किं करोमि। एवं संस्कृतानुकूल वायुमण्डलम् अपि वयं पश्यामः। भिन्नभिन्नदेशेषु भिन्नभिन्नस्थानेषु संस्कृतस्य कथं तत्र पुरोगमनं भवति। कस्मिंश्चित् विद्यालये प्रथमकक्षातः पाणिनीयव्याकरणं पाठयन्ति, कुत्रचित् अनुसन्धाने संस्कृतविषये आयुर्वेदे उक्त विषयान् स्वीकृत्य, आयुर्वेदे नाम संस्कृतेन उक्तान् विषयान् स्वीकृत्य कैंसर इत्यादि रिसर्च मध्ये कथं तत्र अग्रे गमनं तत् अनुसन्धानं कुर्वन्ति।
एतादृश्यः वार्ताः अपि वयं यदि नेट् मध्ये स्मः मध्ये मध्ये बहु पश्यन्तः स्मः तो तेनापि अस्माकम् उत्साहवर्धनं भवति। तो एवं दृश्यद्वयम् अस्माकं पुरतः अस्ति इति एकः विशेषः। अपरं विशेष कतिचन विचारान् अहं केवलम् अस्माकम् आत्मचिन्तनार्थम् अहं निवेदयामि। भवन्तः साक्षिणः सन्ति 90 दशके एकं पेजर् इति नामक उपकरणं पेजर् इति सर्वे अत्र वैद्याः ते सर्वे अत्र स्थापयन्ति स्म एकं लघु उपकरणं तत्र टेक्स्टिङ्ग् कुर्वन्ति तेषां केन्द्रतः आगच्छतु इदानीम् इत्यादि इत्यादि टेक्स्ट् मध्ये मध्ये टेक्स्ट् कर्तुं शक्यते इति 5-6 वर्षाणि तद् पेजर् यः धरति तदेक लेटेस्ट् टेक्नालजि आसीत्। अनन्तरं पेजर् गतं तत् स्थाने मोबैल् आगतम्। मोबैल् टेक्नालजि 5 वर्षाणि 10 वर्षाणि अनन्तरम् इदानीं मोबैल् फोन् मध्ये अपि इदानीम् आगतं स्मार्ट् फोन्। टेक्नालजि कथं कथम् अग्रे अग्रे गच्छति चिन्तयतु। एकं लघु उदाहरणम् अहम् उक्तवान्। एवमेव भिन्न भिन्न क्षेत्रेषु कथं कथं परिवर्तनानि भवन्ति भवन्तः एव पश्यन्तः सन्ति। 20 वर्षपूर्वं 10 वर्षपूर्वं उडुपी कथमासीत्, मणिपाल् कथमासीत्, मङ्गलूरु कथमासीत्, बेङ्गलूरु कथमासीत् वयं जानीमः। इदानीं कथमस्ति वयं पश्यामः। प्रिंटिंग टेक्नोलॉजी मध्ये कथं कथं परिवर्तनानि अभवन् वयं जानीमः। फोटो तत्र साइक्लोस्टाइलतः फोटोकॉपीतः इदानीं वाट्सअप पर्यन्तं कथं प्रगतिः अभवत् वयं जानीमः। पश्यन्तः स्मः दिने दिने प्रगतिः भवति। मम एकः लघु प्रश्नः भवति। संस्कृतक्षेत्रे गत 50 वर्षेषु किं परिवर्तनमस्ति, किं नूतनमस्ति? भवतां विद्यालये, भवतां महाविद्यालये, भवतां संस्कृतपाठशालायां, भवतां संस्कृतविभागे, भवतां संस्कृतकक्ष्यायां किं परिवर्तनम् आगतं? का प्रगतिः जाता? का पुरोगतिः जाता? उदाहरणमेकं वदतु। वयम् एकमपि वक्तुं न शक्नुमः। चिन्तनीयविषयः एषः। अतः अहम् उक्तवान् एषः विशिष्टकालघट्टः। अन्यक्षेत्रेषु संस्कृतक्षेत्रं विहाय अन्यक्षेत्राणि पश्यति चेत् कतिविध पाठ्यक्रमाः आगताः। यदि 50 वर्षपूर्वं मैक्सिमम 300 कोर्सेस् आसन् अथवा 600 कोर्सेस् इति स्वीकरोतु। इदानीं 6000 कोर्सेस् अधिकानि आगतानि। नानाविध लोकोपयोगी पाठ्यक्रमाः। किमर्थं वयं संस्कृतक्षेत्रे एतादृश लोकोपयोगी पाठ्यक्रमान् आनेतुं न शक्तवन्तः? चिन्तनीयविषयः। जगत् परिवर्तमानमस्ति। तदनुगुणम् अस्माभिरपि अस्माकं व्यूहरचना चिन्तनीया। व्यूहरचना चिन्तनीया। रणनीतिः। तत्र शास्त्रेषु परिवर्तनम् अपेक्षितमिति अहं न वदन्नस्मि, परन्तु शास्त्रशिक्षणे नावीन्यं भवितुमर्हति। भाषायां परिवर्तनं नापेक्षितं, भाषाशिक्षणे नावीन्यम् आनेतुं शक्नुमः। अस्माकं व्यक्तित्वे परिवर्तनं नापेक्षितम्, अस्माकं व्यवहारे स्वभावे परिवर्तनम् आनेतुं शक्यते, अस्माकं दृष्ट्यां परिवर्तनम् आनेतुं शक्यते। तो एवं प्रकारेण इदानीं सः समयः अस्ति अस्माकं, यदि वयं कालं न अवगच्छामः किं भवेत्? एकम् उदाहरणं वदामि। एतत् एकम् एन्सैक्लोपीडिया आसीत्। किम् एन्सैक्लोपीडिया? तत्
ब्रिटानिका एन्सैक्लोपीडिया ऑफ ब्रिटानिका इति विश्वकोश 150 वॉल्यूम्स आसन् शताधिकवर्षाणि यावत् विश्वे तत् ब्रिटानिका एन्सैक्लोपीडिया प्रत्येक प्रतिष्ठित गृहे शोकेस मध्ये अभिमान विषय रूपेण एन्सैक्लोपीडिया ऑफ ब्रिटानिका गृहे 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 स्थाप्यते स्म। कोटि कोटि रूप्यकाणां तेषां लाभः भवति स्म तस्याः संस्थायाः शताधिकवर्षाणि यावत्। वैल्यू माइग्रेशन इति वदन्ति गुण किमपि स्थान परिवर्तनम् इति आंग्लभाषायां। पुस्तके जनाः पुस्तकानि पठन्ति स्म। सीडी टेक्नोलॉजी यदा आगतम् अन्यत्र सर्वत्र एतादृश एन्सैक्लोपीडिया सर्वमपि विश्वकोशाः एक सीडी मध्ये उपलभ्यन्ते स्म। ब्रिटानिका एन्सैक्लोपीडिया ब्रिटानिका कंपनी जनाः सीडी कर्तुं न सज्जाः आसन्। डिजिटल टेक्नोलॉजी अडॉप्ट कर्तुं न सज्जाः। वयं सार्धशतवर्षेभ्यः एतावत् प्रॉफिट कुर्मः लाभं कुर्मः अस्माकं किमर्थं परिवर्तनम् अपेक्षितं न कुर्मः। डिजिटल टेक्नोलॉजी यथा आगतम् एन्सैक्लोपीडिया ब्रिटानिका कंपनी सर्वनाशः अभवत्। अद्य तत् नाण्यकैः विक्रीतम् अभवत्। यतः परिवर्तनं बहिः यत् परिवर्तनं जायमानमस्ति तत् ते न अवगतवन्तः न ज्ञातवन्तः। तदनुगुणं स्वस्य कार्यशैल्याः ज्ञानकोशस्य परिवर्तनं न तस्य उपस्थापन पद्धति परिवर्तनं न चिन्तितवन्तः। कथं जनेभ्यः दातव्यं तत् न चिन्तितवन्तः न अवगतवन्तः। आत्मनाशः जातः। एकम् उदाहरणम् अहम् उक्तवान्। एवमेव संस्कृतज्ञैः अपि अस्माभिः बहवः विषयाः चिन्तनीयाः सन्ति। अस्माकं चिन्तनरीतौ परिवर्तनम् अपेक्षितम्। अस्माकं आदर्शेषु परिवर्तनं न, मूलभूत अधिष्ठाने परिवर्तनं न, धारणासु परिवर्तनं न, परन्तु चिंतन रीतौ कार्यक्रम आयोजने व्यवहारे कार्यशैल्यां पाठन पद्धतौ पाठ्यपुस्तकेषु बहु परिवर्तनानि अपेक्षितानि। शताधिकवर्षाणां यः प्रभावः अभवत् तस्मात् प्रभावात् बहिरागन्तुमपि अस्माभिः बहु चिन्तनं करणीयम्। इदानीमपि यानि पाठ्यपुस्तकानि निर्मितानि भवन्ति तेषां पाठ्यपुस्तकानां गैड्स् इत्यादीनां संस्कृतपुस्तकम् इत्युक्ते मुखपुटे किं भवति? एकः प्राचीनकालस्य श्वेतकेशः फलित श्मश्रुः वृद्धः 90-वर्षीयः वटवृक्षस्य अधः उपविष्टः, तस्य पुरतः 4 बालाः, तादृशानि एव चित्राणि। एतदेव संस्कृतस्य चित्रं। यत्किमपि वार्तापत्रे समाचारपत्रे या कापि संस्कृतविषयिणी वार्ता प्रकाशिता भवति चेत् चित्रं किं विजुवल् किं प्राचीनकालस्य। गुजरात प्रान्ते यदा षष्ठकक्षायाः संस्कृत नूतनतया संस्कृतपुस्तक निर्माणम् अभवत् तत् पाठ्यपुस्तकं तदानीन्तन तत्रत्य मुख्यमन्त्रिणः पुरतः गतं। नरेन्द्र मोदी महोदयः तदा मुख्यमन्त्री आसीत्। सः पाठ्यपुस्तकस्य मुखपुट डिज़ाइन दृष्ट्वा उक्तवान्, ये पुराने जमाने का 90 साल बूढ़े विद्वान ऋषि को यहाँ क्यों, आज के नौजवान कैसे कनेक्ट होंगे? एक कंप्यूटर रखो, कंप्यूटर स्क्रीन में पाणिनि अष्टाध्यायी डालो और 4 छात्र कंप्यूटर में अष्टाध्यायी काम कर रहे हैं, ये चित्र है। सः नरेन्द्र मोदी। इतः वयं कामपि दृष्टिं प्राप्तुं शक्नुमः। कथं चिन्तनं करणीयं, कथम् उपस्थापनं करणीयं।
कथम अस्माकं स्थाने एक संभाषण शिबिरं भवति चेत् तस्य संभाषण शिबिरस्य प्रचारपत्रम् आमंत्रण पत्रिका समारोप कार्यक्रमस्य आमंत्रण पत्रिका च कथं मुद्रणीया कथम् उपस्थापनीया तदपि अस्माभिः चिन्तनीयम् तत्र किं वाक्यं गच्छेत् कः शब्दः भवेत् किं चित्रं भवेत् तावत् पर्यन्तम् अस्माभिः चिन्तनं करणीयम् एकं लघु उदाहरणम् उक्तवान् चिन्तन परिवर्तन सन्दर्भे बहवः विषयाः सन्ति तर्हि एतादृशे समये वयं गत 35 वर्षाणां कार्याणां ये प्रयोगाः अभवन् तेषां सर्वेषामपि स्वस्वप्रान्ते अत्र अस्माभिः चिन्तनीयाः शताधिकाः विभिन्नाः उपक्रमाः प्रयोगाः नूतनप्रयोगाः अभवन् उदाहरणार्थं कश्चन एकः प्रयोगः जातः तस्य पुनः पुनः बहुधा प्रयोगः भवितुमर्हति अहं लघु उदाहरणं वदामि क्रीडोत्सवः इति कार्यक्रमः यस्मिन् यथा स्पोर्ट्स् डे भवति प्रातःकालतः सायङ्कालपर्यन्तं नानाविध शारीरकस्पर्धाः परन्तु तासां सर्वासां स्पर्धानां व्याख्यानं रन्निङ्ग् कमेण्ट्री सर्वं संस्कृतेन भवति सञ्चालनं संस्कृतेन भवति भारतस्य अद्य कथं चिन्तनं करणीयम् इत्यस्यापि एकम् उदाहरणम् अहं केवलं वदामि सद्यः अहम् एवमेव मम कश्चन उत्साहः आगतः एकं गीतं रचयितुं प्रयत्नं करोमि संस्कृतेन गीतं रचयितुं प्रयत्तवान् तद् गीतम् एकस्मै बालाय प्रेषितवान् वाट्सप् द्वारा एतद् गीतं कथं तद् संघ स्वयंसेवकः सः संघगीतस्य ट्यून् अनुसारं लिखितवान् एतद् भवान् किञ्चित् दृष्ट्वा तदनुगुणं गातुं शक्यते वा इति वदतु अनन्तरं तस्मै दूरभाषां कृतवान् पृष्टवान् सः किमपि गातुं शक्यते परन्तु अहम् एकं विषयं पृच्छामि वा पृच्छतु भवतः भाषणानि भवतः गीतम् एतत् सर्वं वृद्धानां कृते भवति भारतस्य जनसङ्ख्यायाः अर्धभागः युवानां कृते तत् कनेक्ट् न भवति ममापि कश्चित् पाठः कश्चित् दृष्टिरभवत् तर्हि अस्माभिः पुनश्चिन्तनं करणीयम् अस्माकं कार्यक्रमाः भारतस्य अर्धभागस्य जनानां यथा सम्बद्धः भवेत् सर्वे कार्यक्रमाः शीघ्रं सम्बद्धाः स्युः तथा कार्यक्रमाणाम् आयोजनं करणीयम् अतः अहं क्रीडोत्सव इत्यस्य उल्लेखं कृतवान् बहवः प्रयोगाः सन्ति क्रीडोत्सवः यूनां कृते उत्साहवर्धकः भवति बालानां कृते छात्राणां कृते उत्साहवर्धकः भवतु गीताश्लोकानां कण्ठस्थीकरणं सुभाषितानां कण्ठस्थीकरणम् इत्यादि इत्यादि प्रतियोगिताः भवन्तु नाम परन्तु किञ्चित् एतादृशाः कार्यक्रमाः अपि भवन्तु क्रीडोत्सवसदृशकार्यक्रमाः अपि भवन्तु एवं नूतनप्रयोगाः बहवः पूर्वं कृताः सन्ति तेषां पुनः देशे सर्वत्र प्रतिष्ठानं प्रत्येकं कार्यक्रमाः संस्कृतभारत्याः ये उपक्रमाः सन्ति ते सर्वे अपि सर्वेषु स्थानेषु उदाहरणरूपेण एकैकवारं वा भवेत् तद्विषये वयं सर्वे अग्रे चिन्तयामः एका पद्धतिः अस्माभिः पाठनपद्धतिः आविष्कृता अथवा सर्वैः मिलित्वा परिवर्धिता सरलसम्भाषणपद्धतिः इति तया पद्धत्या भाषाशिक्षणस्य साहित्यशिक्षणस्य शास्त्रशिक्षणस्य विविधप्रयोगाः भवेयुः वस्तुतः गत 35 वर्षाणां प्रयोगकालः इदानीम् अग्रिम 30-35 वर्षाणि यावत् अपरविधप्रयोगकालः भाषा शिक्षणात्मक प्रयोगाः अधिकतया अभवन् भाषा प्रचारात्मक प्रयोगाः अधिकतया अभवन् इदानीम् अस्माभिः करणीयमस्ति
विचारप्रचारस्य प्रयोगः, विविधप्रयोगाः। देशे इदानीं किञ्चन मथनं प्रचलति, वैचारिकक्रान्तिः प्रचलति। पश्चिमदेशतः यद्यदागतं तस्य प्रभावेन अद्य भारतस्य मानसं यद् पश्चिममानसं जातमस्ति तत् पश्चिममानसं परिवर्तनीयं। ततः कुसंस्काराः सर्वे अपसारणीयाः, दोषापनयनं करणीयं, पुनः गुणादानम् इति एवं सत्संस्कारः कर्तव्यः भारतीय जनमानसस्य। तदर्थं संस्कृते निहितानां तत्त्वानाम्, आदर्शाणां, जीवन आदर्शाणां, धर्मतत्त्वानाम् आधारेण वैचारिकक्रान्तिः उत्पादनीया। अत्र विद्यमानैः सर्वैः संस्कृतकार्यकर्तृभिः अस्माभिः चिन्तनीयविषयः। आम्, अद्य संस्कृतहितरक्षणाय संस्कृतभारती एकशक्तिरूपेण अस्ति समग्र भारतदेशे। अद्य इच्छामः चेत् वयं 5,000 स्थानेषु श्वः किमपि कार्यक्रमं कर्तुम् इच्छामश्चेत् कर्तुं शक्नुमः। परन्तु भाषासम्बन्धे अथवा आन्दोलनरूपेण, परन्तु अन्यदपि अस्माभिः चिन्तनीयं। व्यवस्था परिवर्तनम् आनेतव्यं चेत् राष्ट्रे समग्रे देशे व्यवस्था परिवर्तनम् आनेतव्यम् इति चिन्तयतु। शैक्षिकव्यवस्थायां परिवर्तनम् आनेतव्यम्, आर्थिकव्यवस्थायां परिवर्तनम् आनेतव्यम्, राजनीतिव्यवस्थायां परिवर्तनम् आनेतव्यम्, प्रशासनव्यवस्थायां परिवर्तनम् आनेतव्यम्, न्यायव्यवस्थायां परिवर्तनम् आनेतव्यम्, विज्ञाने परिवर्तनम् आनेतव्यम्, उद्योगे परिवर्तनम् आनेतव्यम्। तर्हि एतेषु सर्वेषु परिवर्तनम् आनेतव्यं चेत् कस्य चिन्तनस्य आधारेण परिवर्तनम्? तद् भारतीय चिन्तनं किं? तद् अधिष्ठानं किं? तत् यत् संस्कृतशास्त्रेषु वेदेषु निहितं भारतीयम् अधिष्ठानम् अस्ति, भारतीय दर्शनम् अस्ति, यस्य भारतीय दर्शनस्य आधारेण नवव्यवस्थाः चिन्तनीयाः। तद् भारतीय दर्शनं भारतीयानां कृते कः बोधयति? वयं बोधयितुं शक्नुमः। अस्माभिरेव दातव्यमस्ति। अद्यतन भाषायां तस्य पुनर्व्याख्यानं करणीयम् अस्माभिरेव। संस्कृतभारती कार्यकर्तॄणां पुरतः कीदृशं किञ्चन महत् उत्तरदायित्वमस्ति चिन्तयतु। अस्माकं स्कन्धेषु कीदृशं महत् उत्तरदायित्वमस्ति। न केवलं संस्कृतभाषायाः भाषारूपेण पुनरुज्जीवनं, न केवलं संस्कृतशिक्षणे परिवर्तनं, न केवलं संस्कृतपाठशालाः पुनः सजीवाः भवेयुः, न केवलं संस्कृतपाठशालासु पुनः सुरसरस्वती नृत्यं कुर्यात्, न केवलं संस्कृतविश्वविद्यालयेषु पुनः शास्त्रचर्चा भवेत्, न केवलं संस्कृतविद्यालयेषु संस्कृतकक्ष्यासु अपि संस्कृतं भवेत्, संस्कृतज्ञेषु अपि संस्कृतं भवेत्। एतस्य सर्वस्य आनयितारः परिवर्तनकर्तारः के? वयं। न केवलम् एतावत्, भारतस्य व्यवस्था परिवर्तने संस्कृतज्ञानम् अस्माकम् उत्तरदायित्वं। स्वातन्त्र्य आन्दोलने संस्कृतज्ञानां पात्रमासीत्, योगदानमासीत्। बहवः स्वातन्त्र्यनेतारः, तिलकादयः संस्कृत आधारेण नेतृत्वं दत्तवन्तः। अद्य देशस्य इदानीं या नवचिन्तनक्रान्तिः प्रचलति, तस्यां चर्चायां वयं संस्कृतज्ञाः कुत्र स्मः? चिन्तनीयविषयः अस्माभिः, भवितव्यम् अस्माभिः।
यदि तत्र वयम् अग्रेसराः भवामः तदा संस्कृतम् अपि अग्रे आगच्छति। यदि वयम् अग्रे स्मः तर्हि संस्कृतमपि अग्रे आगच्छति। तत् महदुत्तरदायित्वम् अस्माकं संस्कृतज्ञानां संस्कृतभारती कार्यकर्तॄणाम् अस्ति। सम्पूर्णे देशे संस्कृतक्षेत्रे पुनः नवचैतन्यम् आनेतव्यम्। मित्राणि, अस्माकं मूल्यांकनं कथं करणीयं? यदि वयम् अस्माकं मूल्यांकनं कुर्मः तर्हि कथं मूल्यांकनं कुर्याम? ज्ञानस्य मूल्यांकनं विनयेन करणीयम्। कियान् विनयः अस्ति, विनयः कियान् अस्ति तदनुगुणं तस्य ज्ञानमूल्यांकनं कर्तुं शक्यते। संस्कृतप्रेम्णः मूल्यांकनं संस्कृतार्थं सः कथं सक्रियः अस्ति तेन सक्रियता द्वारा तस्य संस्कृतप्रेम्णः मूल्यांकनं कर्तुं शक्यते। वयं भाषणनिपुणाः संस्कृतसप्ताहे भिन्नभिन्नकार्यक्रमेषु संस्कृतेन सर्वैः संस्कृतार्थं किं किं करणीयं? कश्चन संस्कृतशिक्षकः वर्षे न्यूनातिन्यूनं 20-30 वारं भिन्नभिन्नकार्यक्रमेषु भाषणं करोति। मासे एकवारं, द्विवारं, त्रिवारं, सप्ताहे एकवारं भाषणानि करोति। इदानीं यानि भाषणानि वयं कृतवन्तः तानि वयम् अस्माकं, यद्यपि बहुधा अस्माकं संस्कृतकार्यक्रमाः संस्कृतपाठशालासु संस्कृतछात्राणां संस्कृतशिक्षकाणां मध्ये एव भवति समाजस्य। भवन्तः प्रश्नं कुर्वन्तु, इदानीं कश्चन संस्कृतविद्यालयः अस्ति, संस्कृतमहाविद्यालयः अस्ति, तस्य विद्यालयं परितः, तं विद्यालयं परितः, तं महाविद्यालयं परितः विद्यमानसमाजेन सह संस्कृतस्य कः सम्बन्धः? यदि साक्षात् सम्बन्धः अस्ति तर्हि सः संस्कृतविद्यालयः सामाजिकप्रतिस्पन्दनवान् इति वयं वक्तुं शक्नुमः। पूज्यानां श्रीचरणानाम् आदर्शं वयं स्वीकुर्मः। इदानीं यदा अत्र सम्मेलनस्य एतत् सम्मेलनम् उडुप्यां करणीयमिति यदा प्रथम चर्चार्थम् अस्माकं कार्यकर्तारः पूज्य श्रीचरणानां समीपम् आगतवन्तः तदा ते स्वस्य हृदयस्य एकां पीडाम् उक्तवन्तः। अत्र एतस् जनपदे समाजस्य अत्यन्त उपेक्षिततम भागः इत्युक्ते कोरगसमाज इति नामक एकः समाजः, एकः लघु जातिः, अत्यन्त उपेक्षित अस्पृश्य तथाकथित अस्पृश्य जाति बान्धवाः, तेषां संस्कृतशिक्षा करणीया इति इच्छा अस्ति इति ते अवदन्। अखिल भारत अधिवेशनं भवति, एतन्निमित्तेन कोरगसमाजस्य संस्कृतशिक्षणं भवेत्। तेषां हृद्गतमनोकाङ्क्षा, बहुवर्षाणां मनोवेदना, प्रतिस्पन्दनं कृतवन्तः संस्कृतभारती कार्यकर्तारः। कोरव समाजजनानां बन्धूनां मध्ये एव एकं सम्भाषणशिबिरं प्राचलत्। अत्र एतद् अधिवेशनात् पूर्वम् 800 सम्भाषणशिबिराणि एकस्मिन् जनपदे भवेयुः इति योजनां कृतवन्तः। 150 सम्भाषणशिबिराणि अभवन्। तेषु एकं सम्भाषणशिबिरं कोरगसमाजे। समारोपकार्यक्रमे ते सर्वे पूज्यानां समीपे आगतवन्तः। ते सर्वेभ्यः मन्त्राक्षताः दत्तवन्तः, आशीर्वचनं कृतवन्तः। इतः वयम् अत्र उपविष्टाः कं पाठं पठेम? अग्रिमवर्षेषु बहुषु वर्षेषु अस्माभिः समाजस्य यः उपेक्षितवर्गः अस्ति, यः समाजभागः संस्कृतशिक्षणात् वञ्चितः केनचित् कारणेन, यः समाजभागः संस्कृतज्ञानात्, शास्त्रज्ञानात्, संस्कृतवाङ्मयात् दूरे अस्ति, तान् बन्धून् सर्वान् यदि वयं संस्कृतज्ञाः पाठयामः, तदर्थं यदि वयं समयं दद्मः, तर्हि अस्माकं संस्कृतभारती कार्यकर्तॄणां सामाजिकस्पन्दनम् अस्ति, सामाजिकसंवेदनाशीलता अस्ति इत्यस्य मूल्याङ्कनं भवितुमर्हति। प्रश्नः, संस्कृतकार्यकर्तॄणाम् अस्माकं सेल्फ् इवाल्युयेशन् कथं करणीयम्? यदि एषा दृष्टिः अस्माकम् अस्ति, यदि अस्माकं वार्षिककार्ययोजनायाम् उपेक्षितबन्धूनां संस्कृतशिक्षणस्यापि दृष्टिः अस्ति, तर्हि
अस्माकं सामाजिकस्पन्दनमस्ति। किम् अस्माकम् अग्रिम 10-15 वर्षाणां कार्ययोजनायाम् अयमपि एकः महान् भागः भवितुमर्हति यत् वयं समाजस्य एतादृश उपेक्षितवर्गस्य संस्कृतशिक्षणम् अस्माकम् अवधानबिन्दुषु अन्यतमः भवितुमर्हति वा। पुनश्च संस्कृतस्य पुनरुत्थानकार्यविषये वा संस्कृतप्रचारविषये वा यदा यदा चिन्तनं भवति लोके सर्वेषामपि अस्माकमपि सहजतया केन्द्रसर्वकारेण किं करणीयं, सर्वकारेण किं करणीयम्, एकं निवेदनं करोमि। सर्वकारेण एतत् संस्कृतस्य निमित्तं 4 कार्याणि अपेक्षितानि। केन्द्रसर्वकारेण किं किं करणीयं, राज्यसर्वकारैः किं करणीयं, संस्कृतज्ञैः किं करणीयं, संस्कृतानुरागिभिः सामाजिकैः किं करणीयं, चतुर्धा चिन्तनमस्ति इति चिन्तयतु। परन्तु यावत् पर्यन्तम् इदानीं सामाजिकैः अपि किञ्चित् करणीयं, सर्वकारेण अपि करणीयं, मध्ये अस्ति किल संस्कृतशिक्षकाः इति लिङ्क्, मध्ये संस्कृतशिक्षकाः। यावत् पर्यन्तं समाजे सार्वत्रिकजागर्तिः न भवति तावत् पर्यन्तं सर्वकारः किमपि न करिष्यति, संस्कृतार्थं कर्तुं न शक्नोति। एकं सद्यकालीनम् उदाहरणं वदामि। गतवर्षे फेब्रुवरी 17 दिनाङ्के केन्द्रीयविद्यालय आयुक्तेन सर्वेभ्यः देशे विद्यमानेभ्यः केन्द्रीयविद्यालयेभ्यः एकं परिपत्रं प्रेषितं यत्र 11-12 कक्षयोः संस्कृतपाठनाय शिक्षकनियुक्तिः भवितुमर्हति इति। परन्तु देशे विद्यमान 1200 केन्द्रीयविद्यालयेषु बेङ्गळूरुनगरस्य मल्लेश्वरं केन्द्रीयविद्यालये संस्कृतशिक्षकनियुक्तिः अभवत्। अन्य 1149 केन्द्रीयविद्यालयेषु शिक्षकनियुक्तिः न जाता। तत्र किमर्थं न जाता, बेङ्गळूरु मल्लेश्वर केन्द्रीयविद्यालये किमर्थं जाता, उभयमपि परिशीलयतु। बेङ्गळूरु केन्द्रीयविद्यालयस्य शिक्षकः सः तस्य स्वग्रामः बेङ्गळूरुतः 300 किलोमीटर् दूरे अस्ति, 400 किलोमीटर् दूरे अस्ति। शिक्षकनियुक्ति निमित्तं सूचनापत्रे अस्ति 15 छात्राः अपेक्षिताः। तर्हि 15 छात्राः सङ्ग्रहणीयाः। तेषाम् 11 कक्षायाम् एड्मिशन् भवति विरामकाले। विरामकाले एषः ग्रामे भवति। ग्रामे विद्यमानः एषः स्वविरामस्य 8 दिनानि परित्यज्य मार्गव्ययं स्वयं ऊढ्वा बेङ्गळूरु आगत्य 8 दिनानि विद्यालये स्थित्वा नवप्रवेशकाङ्क्षिणां छात्राणाम् एकैकस्य मेलनं कृत्वा प्रोत्साहनं कृत्वा कथञ्चित् 13 छात्रान् सङ्गृहीतवान्। अतः तत्र आरम्भः जातः। सः सक्रियः आसीत्, अतः एकस्मिन् विद्यालये प्रारम्भः जातः। बहुत्र न जातं। किमर्थं? ये प्राचार्याः आसन् तत् परिपत्रं कस्मै अपि न दर्शितवन्तः एव, सञ्चिकायामेव स्थापितवन्तः। किमर्थं? ते प्राचार्याः सर्वे एतस्मात् समाजात् एव आगताः। समाजे सर्वेषां यत् चिन्तनमस्ति तदेव चिन्तनम् एतेषां प्राचार्याणामपि। किमर्थं संस्कृतम्? अतः ते न अभवन्। तर्हि यावत् पर्यन्तं समाजे सार्वत्रिकजागर्तिः न भवति संस्कृतसम्बन्धे तावत् पर्यन्तं कोऽपि प्राचार्यः संस्कृतसेवा क्वचित् कुर्वन्ति अभिमानेन। अतः अस्माभिः प्राचार्याणां दूषणेन प्रयोजनं नास्ति। समाजे सार्वत्रिक परिवर्तनम् आनेतुं संस्कृतज्ञानाम् अस्माकं सक्रियता अपेक्षिता। तर्हि अस्माकं
संस्कृतप्रेम्णः मूल्याङ्कनम् अस्माकं सामाजिकसक्रियता कारणेन। हा, विद्यालये उत्तमरूपेण पाठनं करणीयं, महाविद्यालये संस्कृतपाठनं करणीयं, शास्त्ररक्षणं करणीयं, काव्यानां निर्माणं करणीयं, व्याख्यानानां लेखनं करणीयं, शास्त्रगोष्ठ्यः भवेयुः। परन्तु एतैः सर्वैः सह लोकानां मध्ये लोकजागरणाय लोकशिक्षणाय कार्यक्रमाः अपि भवेयुः। यावत् पर्यन्तं संस्कृतज्ञाः संस्कृतशिक्षकाः स्वविद्यालयं गृहम् एतद्वयं परित्यज्य समाजमध्ये कार्यं कर्तुं नागच्छन्ति, वीथीषु न अवतरन्ति, तावत् पर्यन्तं संस्कृतस्य उन्नतिः न भविष्यति। अस्माभिः अस्माकं कार्यशैली चिन्तन रीतिः एव परिवर्तनीया। कदाचित् भासते, केचन जनाः वदन्ति विषयः मुख्यः, भाषा न। पूज्यानामेव अस्माकम् आरम्भदिनेषु मार्गदर्शनमासीत्। तैः एव उक्तं, मत्तूर् मध्ये भवद्भिः दुग्धम् आनयतु इति वदति चेत्, कश्चन चषके दुग्धम् आनयति चेत् तत् दुग्धम् आनेतुम् उक्तवान्, चषकं किमर्थम् आनीतवान् इति प्रश्नं पृच्छति चेत् कथं भवति? चषकेन विना दुग्धम् आनेतुं न शक्यते। दुग्धसमानं क्षीरसमानम् अस्माकं संस्कृतिः, चषकसमानम् अस्माकं संस्कृतभाषा इति। तत् उदाहरणं वयं देशे सर्वत्र उक्तवन्तः, वयं प्रशंसाभाजः भवामः, परन्तु तद् अस्माकम् उदाहरणं न, एतेषाम् उदाहरणं। तथा इदानीं दुग्धं मुख्यं वा पात्रं मुख्यं वा इति अत्र वयम् उत्तरं वदामः, बुद्ध्या द्वयमपि मुख्यम् इति। परन्तु अस्माकं व्यवहारे पात्रविषये अस्माकं चिन्तनम् अस्ति वा? सर्वत्र भवन्तः अनुभूतवन्तः स्युः। मम उदाहरणमेव वदामि। अहं यत्र कुत्रापि गच्छामि, कस्मिंश्चित् महाविद्यालये गच्छामि, कस्मिंश्चित् संस्कृतविश्वविद्यालये गच्छामि, प्राचार्येण सह उपविशामि, कुलपतिना सह उपविशामि। कुलपतिः इदानीम् अत्र अन्ये अध्यापकाः अपि उपविष्टवन्तः। कुलपतिः इति अहं न वद, अध्यापकः, विभागाध्यक्षः, संस्कृतप्राध्यापकः, सर्वे संस्कृतज्ञाः, अन्ये अपि संस्कृतज्ञाः उपविष्टवन्तः। मया सह संस्कृतेन वदति, ते परस्परं स्वमातृभाषया वदन्ति। ते सर्वे संस्कृतविद्वांसः, सर्वेपि उपविष्टाः 5 जनाः अपि संस्कृतविद्वांसः, सर्वेपि माम् उद्दिश्य संस्कृतेनैव, परन्तु ते परस्परं पुनः स्वभाषया। तर्हि मया सह यत् ते संस्कृतं वदन्ति तत् संस्कृतप्रेम्णा न। ते जानन्ति अहं संस्कृतं विना अन्यत् न वदामि, यतः संस्कृतभाषणमेव इच्छामि, अतः संस्कृतं। भो, एतादृशं प्रदर्शनं नापेक्षितम् अस्माकं। प्रेम्णा संस्कृतं वदतु, अभिमानेन संस्कृतं वदतु। भवतः संस्कृतप्रीतिः व्यवहारे आगच्छति। इदानीं सर्वम् एतादृश प्रदर्शनेन प्रयोजनं नास्ति। एवं तर्हि पाठने संस्कृतं, कक्षायां संस्कृतं, गृहे संस्कृतं, विद्यालये संस्कृतं, संस्कृतज्ञानां मध्ये परस्परं संस्कृतं, इतरैः सह अपि संस्कृतं। यदि वयं संस्कृतेनैव वदामः तर्हि तेषामपि समानप्रतिस्पन्दनं भवति। मान्य सुमित्रा महाजन महोदय मेलनाय यदा गतवान्, यथा पूर्वं सर्वदा संस्कृते वार्ता भवति स्म, अहं संस्कृते वाक्यम् एकम् उक्तवान्, कार्यक्रम में मैं आती हूँ लेकिन आप भाषण संस्कृत में मैं करना चाहती हूँ, वो कैसे बताइए? प्रतिस्पंदनम इस प्रकार, इतना सरल भाषा है तो हम भी बोल सकते हैं। शायद संस्कृतं न जानन्ति चेदपि अस्माकं संस्कृतभाषणेन तेष्वपि एतादृशस्पन्दनं भवति। भारतस्य सपादशतकोटिजनेष्वपि एतादृशस्पन्दनम् अस्माभिः उत्पादनीयं संस्कृतभाषणेन। भाषणं संस्कृतेन, श्रवणं संस्कृतेन, लेखनं संस्कृतेन, पठनं संस्कृतेन, सा अस्माकं प्रतिबद्धता।
अस्माकं जीवननिष्ठा, जीवन आदर्शः, जीवनप्रेरणा। इदानीं मम विषयः आसीत् यत् सर्वकारः इच्छति चेदपि यावत् पर्यन्तं समाजे यत् पाप्युलर् डिमाण्ड् इति अस्माभिः कथ्यते तत् पाप्युलर् डिमाण्ड् सार्वत्रिक अभियाचना निर्माणं न भवति चेत् सर्वकारः अपि किमपि कर्तुं न शक्नोति, यत्किञ्चित् कर्तुं शक्नोति। परन्तु इदानीं करणीयकार्याणि सन्ति चेत् केन्द्रसर्वकारस्य अपेक्षयापि राज्यसर्वकारैः अधिकं करणीयमस्ति। एतत् स्कूल् शिक्षा, पाठशाला शिक्षा सर्वं संस्कृतविश्वविद्यालयाः अधिकांशाः सर्वे राज्यसर्वकारेषु अस्ति। अतः केन्द्राभिमुखत्वं नापेक्षितं, सर्वकारेण करणीयं चेत् राज्ये राज्ये अस्माभिः गत्वा तत्र क्रियात्मककार्यं करणीयं, ततोप्यधिकं समाजमध्ये कार्यं करणीयं, ततोप्यधिकं संस्कृतज्ञानम् अस्माकं मध्ये कार्यं भवेत्। संस्कृतज्ञानम् अस्माकं मध्ये इत्युक्ते अस्माकं कक्षायां संस्कृतं भवेत्, अस्माकं गृहे संस्कृतं भवेत्। किमर्थं भवितुं न शक्यते? अत्रैव अस्मिन्नेव जनपदे किञ्चित् 100 किलोमीटर् दूरे एकं मैत्रेयी गुरुकुलम् इति अस्ति, यत्र बालिकाः पठन्ति। 10-12 वर्षीयाः बालिकाः प्रातःकालतः रात्रिपर्यन्तं पठनं संस्कृतेन, क्रीडनं संस्कृतेन, भाषणं संस्कृतेन, भोजनं संस्कृतेन, सर्वं संस्कृतेन भवति। 10-12 वर्षीयबालिकाः। अत्रैव चिक्कमगळूरु पार्श्वे जनपदे प्रबोधिनी गुरुकुलमस्ति, तत्रापि एतादृश बालकाः सन्ति, संस्कृतेन पाठयन्ति। अत्र अस्मासु अधिकांशाः संस्कृतशिक्षककार्यकर्तारः सन्ति। इतः पूर्वमपि अहं बहूनाम् उदाहरणम् उक्तवान्। अस्यैव जनपदस्य श्रीधराचार्यस्य उदाहरणं वयं श्रुतवन्तः, गुजरातस्य जाह्नवी भगिन्याः प्रयोगाणाम् उदाहरणं श्रुतवन्तः। सद्यकालीनम् एकम् अपरं नूतनम् उदाहरणं वदामि। चिक्कमगळूरु प्रान्ते शृङ्गेरी इत्यत्र कश्चन कृष्णमूर्ति इति संस्कृतशिक्षकः 10 वर्षेभ्यः विद्यालयेषु पाठयति। 7 वर्षाणि सः पश्यन्नेव आसीत्। पाठने कथं पाठनं करणीयम् इत्येतस्य न स्फुरितं। 5-6 वर्षानन्तरं सः कन्नडमाध्यमेन पाठयति स्म। सः परिवर्तितवान्। किं कृतवान्? 8मकक्षा छात्राणाम् आरम्भ 6 वर्षाणि पाठ्यपुस्तकमेव न स्वीकरोति। प्रथमम् 1 मासं केवलं सम्भाषणं पाठयति, अनन्तरं लिपिं पाठयति, अनन्तरं पठनं पाठयति। एवं 6 मासपर्यन्तं कक्ष्या व्यवहाराय यावत् संस्कृतम् आवश्यकं तावत् संस्कृतम्, अपि च वेगेन पठनकौशलम्, एतद्वयं भिन्नभिन्न उपायैः सः शिक्षितवान्। तेन कारणेन तदनन्तरं मासत्रये एव सम्पूर्ण पाठ्यपुस्तकं सः पाठयितुं, संस्कृतमाध्यमेन पाठयितुं समर्थः भवति। तेषामेव तथैव 9मकक्षायाम् अधिकं संस्कृतमाध्यमेन पाठयति। पुनः प्रथमदिनतः सः संस्कृतेन लेखनकार्यं कारयति। प्रतिदिनं प्रथमदिनादारभ्य 8मकक्षायां 6 वाक्यानि 6 पङ्क्तिषु तेन छात्रेण संस्कृतेन लेखनं करणीयम्। प्रतिदिनं सायङ्काले सः 30-40 छात्राणां लेखनकार्यस्य परिष्कारं करोति। प्रतिदिनं तदर्थं 2-3 घण्टाः सः व्ययीकरोति। तेन कारणेन 10मकक्षां यावत् आगच्छन्ति छात्राः संस्कृतेन भाषन्ते, संस्कृतेन लिखन्ति, अपि च पाठ्यपुस्तकं विना एव तेषां पाठनं भवति। परिणामः कः अभवत्? तस्य यः विद्यालयः अस्ति शृङ्गेरीनगरे अत्यन्त पृष्ठतः विद्यमानविद्यालयः। एष इदानीं 10 वर्षेषु आरम्भ 6-7 वर्षेषु 70% छात्राः कन्नडं पठन्ति स्म, 30% छात्राः संस्कृतं पठन्ति स्म। गत 3-4 वर्षेषु इदानीं संस्कृतछात्राः 70% अभवन्, कन्नडछात्राः 30% अभवन्। पाठ्यक्रमः स एव, पाठ्यपुस्तकं तदेव, शिक्षकः अपि स एव, परन्तु पाठनपद्धतिः भिन्ना। संस्कृतभाषया पाठनं,
यदि शृंगेरी नगरे तादृश सामान्य विद्यालये कृष्णमूर्ति कर्तुं शक्नोति किमर्थं संस्कृत भारत्याः दिग्गजाः अतिरथ महारथाः अत्र शिक्षकाः वयम् उपविष्टवन्तः बहूनि सम्भाषण शिबिराणि ग्रामे ग्रामे सम्भाषण शिबिराणि चालयामः किमर्थम् अस्माकं कक्षायां वयं सम्भाषण माध्यमेन पाठयितुं न शक्नुमः चिन्तयन्तु लोके सर्वत्र सम्भाषण शिबिराणि कुर्मः भवन्तः सर्वे न पाठयन्तः सन्ति इति अहं न वदन्नस्मि जानामि जोधपुर प्रान्तस्य तक्षसिंहम् एवं बहवः अत्र सन्ति ये ग्रामे ग्रामप्रदेशे कक्षायां संस्कृतमाध्यमेन पाठयन्तः सन्ति परन्तु मम निवेदनम् एतद् सार्वत्रिकरूपेण यदि वयं समग्र भारतदेशे सर्वत्र संस्कृत कक्षासु संस्कृत सम्भाषण माध्यमेन सरल सम्भाषण पद्धत्या पाठयामः तर्हि 3-5 वर्षाभ्यन्तरे 5 कोटि छात्राः संस्कृतेन भाषणं कर्तुं समर्थाः भवेयुः। भारते इदानीम् इंग्लिश भाषण समर्थाः केवलं 2% जनाः इंग्लिश जानन्ति 2% जनाः इंग्लिश भाषण समर्थाः केवलं 1% जनाः परन्तु वयं 10 वर्षाभ्यन्तरे 4% जनान् संस्कृत भाषण समर्थान् कर्तुं शक्नुमः यदि संस्कृत शिक्षकाः वयं मनः कुर्मः। चिन्तयतु मम ग्रामे अहं मम विद्यालयस्य सर्वान् छात्रान् संस्कृत भाषण समर्थान् करोमि मम ग्रामे कीदृश परिणामः भवेत् समीपवर्ती ग्रामेषु कीदृश परिणामः भवेत्। भवन्तः जानन्ति यत् गोपालस्वामी महोदयस्य अध्यक्षतायाम् एक विजन एंड रोड मैप फॉर डेवलपमेंट ऑफ संस्कृत इति एक प्रस्तुतिः कृता आसीत् बहुशः तस्य प्रतिकृतिः अत्र भवद्भिः अपि दीयेत दत्तं स्यात्। तस्मिन् याः संस्तुतयः सन्ति तासु एका संस्तुतिः अस्ति संस्कृतवर्षम् इति संस्कृतशिक्षावर्षम् इति आचरणीयम् इति। तद् यद्यपि 2017-18 इति उक्तमस्ति तत् इदानीं न शक्यं स्यात्। चिन्तयतु सर्वकारः अङ्गीकरोति वा न वा करोति वा न वा तदधीनाः वयं न स्मः अस्माकं योजना सर्वकाराधीना न। भवन्तः स्मरेयुः 1992 वर्षे वयम् 8 वर्षाणां कार्ययोजनां कृत्वा 2000 वर्षं संस्कृतवर्षम् इति आचरणीयम् इति 8 वर्षपूर्वं योजनां कृतवन्तः। तदनुगुणं 2000 वर्षं समग्र भारतदेशे संस्कृतवर्षम् इति आचरितम् सर्वकारेण अपि तत् सम्मतम् आसीत्। चिन्तयतु वयं निश्चयं कुर्मः कदा इति अनन्तरं कदाचित् कार्यकर्तारः चिन्तयित्वा 2 वर्षानन्तरं 3 वर्षानन्तरं 5 वर्षानन्तरं 1 वर्षं वयं संस्कृतवर्षम् इति निश्चित्य तदर्थं 5-6 वर्षाणां सज्जतां कृत्वा तस्मिन् वर्षे सर्वेषां जनानां संस्कृतशिक्षणं कोटि जनानां संस्कृतशिक्षणस्य कार्यक्रमं वयं चिन्तयामः कीदृशम् अद्भुतं परिवर्तनम् आगन्तुं शक्येत। तर्हि अस्माभिः तादृश योजनाः करणीयाः अग्रिमवर्षाणां कृते। शक्त्यनुसारम् अस्माकं योजना भवेत् परन्तु तत्र नावीन्यं भवितुमर्हति पराक्रमचिन्तनं भवितुमर्हति साधैषा भवितुमर्हति। संस्कृतभारत्याः कार्यकर्तारः त्रिविक्रमपदवन्तः भवेयुः पौरुषस्य विग्रहवन्तः भवेयुः असामान्यचिन्तनम् अस्माभिः कर्तव्यम्। भविष्यतः भव्ययोजना करणीया महायोजनाः एव करणीयाः। पदस्थापनसमये शक्त्यनुगुणम् एकम् एव पदं स्थापयामः। चलनम् एकं पदं स्थापयित्वा एव भवति परन्तु मम लक्ष्यं 1000 मैल गमनस्यापि लक्ष्यं भवेत् सुदूरगमनस्यापि लक्ष्यं भवेत् महतः आरोहणस्य लक्ष्यं भवेत् परन्तु चिन्तनं स्वल्पं न। आरोहणसमये सामान्य पर्वतारोहणम् इति न हिमालयस्य आरोहणं करोमि हिमालयस्य न गौरीशङ्करस्य शिखरस्य आरोहणं करोमि तदुन्नतं शिखरस्य आरोहणं करोमि। महत् चिन्तनं कुर्मः वयं
उदाहरणानि उपस्थापनीयानि अस्माभिः, बहुविधानि उदाहरणानि उपस्थापनीयानि। इदानीम् उदाहरणार्थं वयम् अर्थशास्त्रं, संस्कृते अर्थशास्त्रं बहु अस्ति, मैनेज्मेंट बहु अस्ति, साइंस बहु अस्ति, एतद् तस्य उदाहरणानि उपस्थापयामः, अस्माकं प्रदेशे किञ्चित् कृत्वा दर्शयामः, अध्ययनं कृत्वा किञ्चित् निष्कर्षं दद्मः। इदानीं सः कालः आगतः अस्ति। भिन्नभिन्नप्रयोगाः, एकैकसंस्कृतज्ञः, एकैकसंस्कृतशिक्षकः एकैकं विषयं स्वीकृत्य अध्ययनं कृत्वा तत्र उदाहरण उपस्थापनं कुर्यात्। कस्यचित् आदर्शस्य पाठनस्य आदर्शस्य उदाहरणम् उपस्थापयतु, संस्कृतविज्ञानस्य उदाहरणम् उपस्थापयतु, संस्कृत अर्थशास्त्रस्य उदाहरणम् उपस्थापयतु, नवीनपाठ्यक्रमस्य उदाहरणम् उपस्थापयतु। विश्वविद्यालयाः, महाविद्यालयाः, संस्कृतस्य विश्वविद्यालयाः, संस्कृतस्य महाविद्यालयाः, एते अपि बहुविधानि उदाहरणानि उपस्थापयेयुः। समये समये याः याः समस्याः आगच्छन्ति, सामाजिकसमस्याः, तासां समस्यानाम् उत्तरदानं संस्कृतभारती अपि दद्यात्। स्थाने स्थाने विद्यमानाः वयं कार्यकर्तारः समाजस्य सर्वविधजनानां सम्पर्काय प्रयत्नं कुर्यामः। चिन्तयतु, यथा वयं गतवर्षे पूर्ववर्षे गृहे गृहे संस्कृतम् इति योजनां स्वीकृत्य 5 लक्ष गृहेषु गतवन्तः। सम्पर्कसप्ताहः इति समाजस्य सर्वगण्यानां सम्पर्कस्य काचित् विशिष्टकार्ययोजना। कस्मिंश्चित् वर्षे कस्मिंश्चित् स्थाने सर्वेषां लेखकानां चिन्तकानां सम्पर्कस्य कार्ययोजना। कस्मिंश्चित् स्थाने कस्मिंश्चित् नगरे यावन्तः प्राचार्याः सन्ति, जयपुरनगरम् इति स्वीकरोतु, उदाहरणार्थं वदामि, जयपुरनगरे सर्वेषां प्राचार्याणां सम्पर्कं कुर्वन्ति संस्कृतभारती कार्यकर्तारः। भोपाल नगरे सर्वेषाम् अधिवक्तॄणां सम्पर्कं कुर्वन्ति संस्कृतभारती कार्यकर्तारः। भुवनेश्वर नगरे सर्वेषां वैद्यानां सम्पर्कं कुर्वन्ति संस्कृतभारती कार्यकर्तारः। एवं प्रकारेण बहुविधचिन्तनं करणीयं, कर्तुं शक्यते अस्माभिः। एवं नूतनरूपेण आदर्शोपस्थापनस्य कार्यक्रमाः संस्कृतभारत्या अस्माभिः चिन्तनीयमस्ति। एतस्य सर्वस्य कर्तारः के इति यदा प्रश्नः आगच्छति, वयम् इत्येव। वयम् अन्येभ्यः तर्जनी दर्शकाः न, अन्य परमुखप्रेक्षिणः न, वयं स्वयं। एतावत्पर्यन्तं संस्कृतभारती स्वयं स्थाने स्थाने कार्यं करोति, करणीयम्, अग्रे अपि करणीयम्। परन्तु केवलं संस्कृतभारती केवलं किमर्थं संस्कृतप्रचारकार्यं कुर्यात्? समाजे शतशः सहस्रशः प्रत्येकस्थाने शैक्षिकसंस्थाः सन्ति, धार्मिकसंस्थानानि सन्ति, सांस्कृतिकसंस्थाः सन्ति, सामाजिकसङ्घटनानि सन्ति। संस्कृतं तु तेषामपि अस्ति। तैः सर्वैः अपि संस्कृतकार्यं करणीयं। तर्हि अस्माभिः तेभ्यः सर्वेभ्यः किञ्चित् किञ्चित् संस्कृतकार्यं दातव्यम्। यथा बहूनां व्यक्तीनां संस्कृतकार्ये योजनं करणीयं, तथैव बह्वीनां संस्थानां, बह्वीनां परिषदां, सङ्घटनानां, सङ्घानाम् अपि संस्कृतकार्ये योजनं करणीयं। तदा एव संस्कृतं किञ्चन जन आन्दोलनं भवेत्। तथा अपि अस्माभिः प्रयत्नाः करणीयाः, प्रयोगाः करणीयाः। एवं प्रकारेण संस्कृतभारती कार्यकर्ता उदाहरणभूतः सन् संस्कृतकार्यं चिन्तयेत्। सर्वमपि स्वस्य आदर्शेण, स्वस्य प्रयत्नेन, स्वस्य उदाहरण उपस्थापनेन, स्वस्य व्यवहारेण, विनयेन एव एतत् साधयितुं शक्यते। अद्य संस्कृतभारतीम् अस्मान् दृष्ट्वा जनाः अवगच्छन्ति। नगरे नगरे यः संस्कृतभारती कार्यकर्ता अस्ति, तं दृष्ट्वा संस्कृतभारती का कीदृशी। यदि सः संस्कृतभारती कार्यकर्ता विनयवान्, संस्कृतभारत्याः सर्वे अपि उत्तमाः।
यदि सः संस्कृतभारती कार्यकर्ता विद्यालये सर्वैः शिक्षकैः सह कलहं करोति तस्य विद्यालयस्य केऽपि संस्कृतभारत्या सह सम्मिलिताः न भवन्ति। अद्य प्रातः आरभ्य सायंपर्यन्तम् अहं त्रीन् कार्यकर्तॄन् किञ्चित् रूक्षतया किमपि उक्तवान्। आगमनसमये अहमेव आत्मानं चिन्तितवान्, एतं विषयं भवान् कथं वदति, सर्वैः कथं भवितव्यम् इति भवानेव प्रातःकालतः त्रीन् तर्जितवान्, त्रयः कार्यकर्तारः दूरं गताः, भवति एवं भवति। वयं किञ्चिदपि कथनं यदि अन्यथा भवति, एकः कार्यकर्ता नष्टः भवति, जनाः अपि नष्टाः भवन्ति। एवं संस्कृतज्ञानम् अस्माकं वाण्याः कारणतः जनाः समीपम् आगच्छन्ति, अस्माकं वाण्याः कारणतः जनाः दूरं गच्छन्ति। संस्कृतज्ञस्य अस्माकं स्वस्य वाणी कथं भवेत्, व्यवहारः कथं भवेत्, जीवनं कथं भवेत्, एतदनुगुणं संस्कृतभारत्याः चित्रं समाजे भवति। एवं वयम् अत्र विद्यमानाः सर्वे अपि अस्माकं चिन्तनरीतिकारणेन, अस्माकं पाठनरीतिकारणेन, अस्माकं शिक्षण, अस्माकं सक्रियता कारणेन, अस्माकम् आदर्शाणां कारणेन समाजे किञ्चित् नूतनं नावीन्यम् आनयामः, नवपरिवर्तनम् आनयामः। केषुचित् 10-15 वर्षेषु पुनः यथा संस्कृतभाषा जनभाषा भवेत् तथा स्वप्नं पश्यामः। स्वप्नं सर्वेषाम् अस्माकम् अपेक्षितं। मम ग्रामः संस्कृतग्रामः भवेत्, मम विद्यालयः संस्कृतविद्यालयः भवेत्, मम क्रीडाङ्गणविद्यालये क्रीडाङ्गणे छात्राः संस्कृतेन क्रीडेरन्, मम ग्रामे विपण्यां आगच्छन्तः जनाः संस्कृतेन वदेयुः, अहं संस्कृतज्ञः भवेयम्, मम पुत्रः संस्कृतज्ञः भवेत्। पुत्रः अन्यविषयान् पठन्नपि, इंजिनियरिंग MBBS MBA पठन्नपि प्रातः सायं गृहे संस्कृतं पठितुं शक्नोति। तेन माध्यमेन अपि अहम् इच्छामि चेत् मम पुत्रं संस्कृतपुत्रं कर्तुं शक्नुयाम् एकैकः। अत्र विद्यमानानाम् अस्माकं सर्वेषामपि चिन्तनं कथम्, अहमपि संस्कृतज्ञः, पुत्रः अपि संस्कृतज्ञः, पौत्रः अपि संस्कृतज्ञः, प्रपौत्रः अपि संस्कृतज्ञः, प्रपौत्रपुत्रः अपि संस्कृतज्ञः, प्रपौत्रप्रपौत्रः अपि संस्कृतज्ञः, प्रपौत्रप्रपौत्रः अपि संस्कृतज्ञः भवेत् इति एवं प्रकारेण अस्माकं चिन्तनं भवेत्। एषा संस्कृतभाषी परम्परा एवं वर्धेत। काचित् सरोजिनी देवी त्रिपाठी इति एका महिला अस्ति प्रयागे, अहं सर्वदा तां स्मरामि। पुत्रद्वयं, चतस्रः पुत्र्यः, 6 अपत्यानि अपि संस्कृत आचार्यपर्यन्तं पाठितवती। केवलं तावत् न, चतस्राणां पुत्रीणां कृते अन्विष्य संस्कृतज्ञेन सह विवाहं कारितवती। सा माता अस्माकं सर्वेषां कृते आदर्शभूता। एवं प्रकारेण वयं संस्कृत मातृभाषी परम्परायाः अपि पुनरुज्जीवनं कुर्मः। गृहे गृहे पुनरपि संस्कृतं विलसतां, ग्रामे ग्रामे संस्कृतं विलसेत्। एतादृशस्य सुन्दरस्य नवभारतस्य निर्माणाय वदतु संस्कृतम्।